एपीजी पाठशालायां भवतां सुस्वागतम्। अहमस्मि डॉक्टर हरीश चंद्र तिवारी, राष्ट्रीय संस्कृत संस्थान जयपुर परिसरे साहित्य विभागे सहायकाचार्य पदे कार्यरतोऽस्मि। एपीजी पाठशालायां मृच्छकटिक नामधेयं महाकविशूद्रक प्रणीतं प्रकरणं निर्धारितम् अस्ति। इदानीं तस्यैव अध्ययनं वयं करिष्यामः। मृच्छकटिकं महाकविशूद्रकस्य अतीव सुप्रसिद्धः ग्रन्थः वर्तते। भवन्तः जानन्ति, काव्यम् एतादृशं वस्तु अस्ति येन नैकानि प्रयोजनानि सम्पादितानि भवन्ति। उक्तमपि संसारविषवृक्षस्य द्वे एव मधुरे फले काव्यामृतरसास्वादः संगः सज्जनैः सह। काव्यामृतरसास्वादः यस्य प्रशंसा शास्त्रेषु यत्र द्रष्टुम् उपलभ्यते। अस्य काव्यस्य प्रयोजनानि प्रतिपादितानि आचार्य मम्मटेन। काव्यं यशसेऽर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृत्तये कान्तासमिततयोपदेशयुजे। काव्येन यशः भवति, अर्थप्राप्तिः भवति, व्यवहारज्ञानं भवति, शिवेतरक्षतिः भवति, सद्यः परनिर्वृत्तिः भवति, कान्तासमिततया उपदेशप्राप्तिरपि भवति इति आचार्य मम्मटेन उक्तमस्ति। अतएव काव्याध्ययने सर्वेषां प्रवृत्तिः स्वाभाविकी। इदं काव्यं भवति द्विविधं, श्रव्यकाव्यं दृश्यकाव्यञ्च। श्रव्यकाव्यं श्रोतुं योग्यं भवति, यथा रघुवंशमहाकाव्यं, मेघदूतं, कुमारसम्भवम् इत्यादि। तथैव दृश्यकाव्यं यद् भवति तद्द्रष्टुं योग्यमपि भवति, श्रोतुं योग्यमपि भवति, यथा सुप्रसिद्धम् अभिज्ञानशाकुन्तलं नाटकम्। अस्य दृश्यकाव्यस्य 10 रूपककारेण अन्यैः आचार्यैश्च 10 भेदाः प्रतिपादिताः। तेषु 10 प्रकारेषु रूपकेषु अन्यतमं प्रकरणनामधेयः प्रकारः। इदं मृच्छकटिकं यद् वर्तते तत् प्रकरणमेव अस्ति। एकश्चन्द्रस्तमो हन्ते किमतारा शतैरपि। ईदृशं विलक्षणं रूपकं मृच्छकटिकं महाकविना शूद्रकेण लिखितं, यस्य यशः सर्वत्र व्याप्तं शोभायमानं दृश्यते। अत्र यद्यपि अयं ग्रन्थः विशालः विपुलकलेवरः वा वर्तते, अस्य अध्ययनं केवलेन व्याख्यानेन एव भवितुं नार्हति। अस्य विशिष्ट अध्ययनस्य कृते तु अध्ययनं पृथक्तया करणीयं भवति। तथापि सर्वेषां रुचिः जागृता स्यात्, सर्वेषां रुचिः अत्र भवेत् इति धिया अस्य मृच्छकटिकस्य 8 पाठाः प्रकल्पिताः सन्ति। यत्र प्रथमपाठे मृच्छकटिकस्य सामान्यपरिचयः अस्माभिः प्रदत्तः, और तदनन्तरं 5 पाठाः अन्ये कल्पिताः, यत्र द्वयोः अङ्कयोः विशिष्टानाम् अंशानां व्याख्यानं वर्तते। तदनु 7मे पाठे प्रमुखानां मृच्छकटिकस्य पात्राणां चरित्रचित्रणं प्रदत्तमस्ति। 8मे च पाठे विशिष्टाः काश्चन सूक्तयः मृच्छकटिके सुप्रसिद्धाः, यासां व्याख्यानं तत्र कृतं वर्तते। भवतु मृच्छकटिकस्य अध्ययनात् स्वभावतः एव केचन प्रश्नाः समुदिताः भवन्ति। मृच्छकटिकशब्दस्य कः अर्थः? मृच्छकटिके कति अङ्काः? कः मृच्छकटिकस्य नायकः? का च नायिका? किं नाम रूपकं? रूपकस्य कति प्रकाराः? शूद्रकः कः? शूद्रस्य जन्मस्थानादिविषये जिज्ञासा इत्यादयः नैकाः प्रश्नाः समुदिताः भवन्ति, येषां समाधानम् अस्मिन् प्रथमे पाठे वयं करिष्यामः। नाट्यशास्त्रे भरतमुनिना लिखितमस्ति यत् सांसारिकान् प्राणिनः खिन्नान् अवलोक्य इन्द्रादयो देवाः ब्रह्मणः समीपं गत्वा
एतादृशस्य वेदस्य निर्माणाय प्रार्थितवन्तः येन वेदानधिकारिणां स्त्रीशूद्रादीनामपि मनोरञ्जनं स्यात् इति श्रुत्वा ब्रह्मा चतुरः वेदान् अनुस्मरन् चतुर्वेदाङ्गसम्भवं नाट्यवेदं चक्रे। उक्तमपि नाट्यशास्त्रे एवं संकल्प्य भगवान् सर्ववेदान् अनुस्मरन् नाट्यवेदं ततश्चक्रे चतुर्वेदाङ्गसम्भवं जग्राह पाठ्यं ऋग्वेदात् सामभ्यो गीतिमेव च यजुर्वेदाद् अभिनयान् रसान् अथर्वणादपि। नाट्यस्य निरतिशयं महत्त्वं प्रतिपादयन् भरतमुनिः कथयति, न तज्ज्ञानं न तच्छिल्पं न सा विद्या न सा कला जायते यन्न काव्याङ्गम् अहो भारो महाकवि। एतादृशं किमपि ज्ञानं नास्ति, एतादृशं किमपि शिल्पं नास्ति, एतादृशी कापि कला नास्ति, एतादृशः कश्चन योगः नास्ति यत् नाट्ये न दृश्यते। अर्थात् सर्वासां विद्यानां समाहारः नाट्ये भवति। उपर्युक्त विवेचनेन ज्ञायते यत् भारते नाट्यपरम्परा प्राचीनकालादेव निरन्तरं प्रवहमाना वर्तते। अस्यामेव परम्परायां महाकविशूद्रकस्य मृच्छकटिकस्य संस्कृतनाट्यसाहित्ये स्वस्य वैलक्षण्याय विश्वविख्यातं विद्यते। अस्य वैलक्षण्यस्य मुख्य आधारः विद्यते अस्याः नाट्यकृतेः कथानायकस्य वस्तुवादिस्वरूपं। भासकालिदासभवभूतिप्रभृतीनां नाट्यकाराणां नाट्यलेखनपद्धतिं विहाय शूद्रकेणो जीवनस्य यत् चित्रम् अत्र प्रस्तुतमस्ति तत् सर्वथा नावीन्यं भजते। नाट्यकारः शूद्रकः अत्र समकालिकजीवनस्य चित्रं प्रस्तोतुं वाञ्छति स्म। अतस्तेन नाट्यस्य प्रकरणविधाचिता यत्र कथानकं प्रख्यातस्य इतिहासस्य सीमनिबद्धं नैव भवति। अर्थात् कवेः कल्पना पूर्णतया स्वतन्त्रा भवति। एतत् स्वतन्त्रकविकल्पनावशात् मृच्छकटिकम् अद्वितीयं महत्त्वं भजते। नेपथ्ये राष्ट्रविप्लवम् एकं पृष्ठभूमेः रूपे संस्थाप्य प्रकरणेऽस्मिन् उदारव्यापारिणः चारुदत्तस्य कथा प्रस्तुता अस्ति। चारुदत्तः व्यापारी तु अस्ति एव, परन्तु सः अत्यन्तं सहृदयः दानशीलश्चापि अस्ति। दारिद्र्यं तस्य कृते एतदर्थं पीडाकरम् अस्ति यत् सः कस्यचिदपि जनस्य धनादिना साहाय्यं नैव कर्तुं शक्नोति। दरिद्रं चारुदत्तं नायकत्वेन अत्र स्वीकृत्य शूद्रकेण गतानुगतिकस्य राज्ञः देवतायाः वा जीवनं बहिष्कृतमस्ति। कवेः कल्पना क्रान्तिकारिणी आसीत्। एका गणिका यदि वास्तविकप्रेमयुता गृहिणी भवितुमिच्छेत् तर्हि समाजस्य कीदृशी प्रतिक्रिया भवति इत्यस्य सुन्दरं चित्रणम् अत्र द्रष्टुं शक्यते। गणिकां बलात् भोक्तुम् अभिलषतः राजस्यालस्य मनोभावाः क्रियाकलापाश्च अस्मिन् प्रकरणे नाटकीयाः स्थितिः उत्पादयन्ति। अपि च मध्यमवर्गीय जनसमाजेन सह राजानुगृहीतजनानां दुराचरणस्य एकं पूर्णाङ्गं चित्रं मानसपटले प्रतिबिम्बितं भवति। मूलभूतस्य अस्य कथानकस्य समान्तराल राजद्रोहस्य कथा प्रवाहिता अस्ति। अस्मिन् नाट्ये मध्यमवर्गीयस्य अधमवर्गीयस्य च जनसमाजस्य प्राधान्यात् प्राकृतभाषायाः आधिक्यं विद्यते। अपरत्र संस्कृतनाट्ये एतावत् विधानां प्राकृतभाषाणां प्रयोगः नास्ति। एतेन शूद्रकस्य वस्तुवादिता स्पष्टा भवति। वस्तुदृष्ट्या नेतृदृष्ट्या रसादिदृष्ट्या च सर्वोत्तममिदं प्रकरणं समाजस्य कृते दर्पणवत् कार्यं करोति इति सुविदितमेव विपश्चिताम्। रूपकस्य परिभाषा दृश्यश्रव्यत्वभेदेन पुनः काव्यं द्विधा मतं दृश्यं तत्राभिनेयं तद्रूपात्तु रूपकम् इति। साहित्यदर्पणकारोक्त्या वाङ्मयं काव्यं वा द्विविधं भवति, दृश्यकाव्यं श्रव्यकाव्यं च। श्रव्यकाव्यं पठनपाठनश्रवणद्वारा हृदयानां हृदयमानन्दयति, दृश्यकाव्यं नेत्रमाध्यमेन दर्शकानां हृदयमानन्दयति। संस्कृतसाहित्ये दृश्यकाव्यस्य कृते रूपकम् इति शब्दः प्रयुक्तो भवति। अत्र अभिनयावस्थायां नटे नट्यांच नाटकीयपात्राणाम् अनुकार्याणां वा आरोपात् इदं रूपकम् उच्यते। भरतमुनेः नाट्यशास्त्रे नाट्यस्य समस्तानां तत्त्वानां साङ्गोपाङ्गं विवेचनं कृतमस्ति। तत्र नाट्यस्य कृते लोकवृत्तानुकरणं नाट्यं, लोकोपदेशजननं, विश्रान्तिजननं च इत्यादि निगदितमस्ति। महाकविकालिदासेन नाट्यस्य कृते चाक्षुषक्रतुरिति शब्दः प्रयुक्तः अस्ति, येन नाट्यस्य निरतिशयं महत्त्वं सिद्धं भवति। रूपशब्दः मूलतः चक्षुर्विषयं द्योतयति। चक्षुर्ग्राह्यो गुणरूपम् इति लक्षणेन। अतएव दृश्यकाव्यस्य कृते प्रयुक्तं जातिवाचकं नाम रूपं रूपकं वा अस्ति। 10 रूपककारानुसारेण रूपं दृश्यतयोच्यते, तदेवं नाट्यं दृश्यमानतया रूपमुच्यते। नीलादिरूपवत्
इति कथनस्य आशयः अस्ति यत् नीलपीतादिरूपं यथा वयं स्वचक्षुरिन्द्रियमाध्यमेन गृह्णीमः तथैव नाट्यमपि रङ्गमञ्चे अत एव तद्रूपं रूपकं वा। अनेन प्रकारेण ज्ञायते यद् रूपकशब्दस्य अर्थः नाट्यं भवति, परन्तु नाटकस्य पर्यायवाचित्वे रूपकशब्दः अपेक्षाकृत अधिकः प्रचलितः अस्ति। रूपकस्य प्रकारविषये नाट्यशास्त्रे लिखितं नाटकं सप्रकरणम् अंको व्यायोगेव च भाणः समवकारश्च वीथि प्रहसनं डिमः इहा मृगश्च विज्ञेयो दशमो नाट्यलक्षणे। उपर्युक्तकारिकानुसारेण रूपकस्य 10 प्रकाराः निम्नप्रकारेण सन्ति। नाटकं प्रकरणम् अंकः व्यायोगः भाणः समवकारः वीथि प्रहसनं डिमः इहा मृगः। मृच्छकटिकस्य प्रकरणत्वं। मृच्छकटिकम् एकं प्रकरणं विद्यते। अस्मिन् प्रकरणस्य प्रायः सर्वाणि लक्षणानि समुपलभ्यन्ते। नाटकस्य अत्र अनेकेषां लक्षणानाम् अनुपलब्धत्वात् मृच्छकटिकं नाटकं नैव भवितुं शक्नोति। साहित्यदर्पणकारेण 10 रूपककारेण च मृच्छकटिकं प्रकरणत्वेन स्वीकृतमस्ति। प्रकरणस्य लक्षणम् उक्तं साहित्यदर्पणे। भवेत् प्रकरणं वृत्तं लौकिकं कविकल्पितं शृङ्गारोऽङ्गी नायकस्तु विप्रो मात्योऽथवा वणिक् सापाय धर्मकामार्थ परो धीरप्रशान्तकः नायिका कुलजा क्वापि वेश्या क्वापि द्वयं क्वचित् तेन भेदास्त्रयस्तस्य तत्र भेदस्तृतीयकः कितवद्यूतकारादि विटचेटकशङ्कुलः। अर्थः प्रकरणस्य वृत्तान्तः लौकिकः कविकल्पितश्च भवति। अस्य मुख्यः रसः शृङ्गारः भवति। अत्र नायकः विप्रः अमात्यः वणिक् वा भवति। सः धीरप्रशान्तः भवति। विपरीतपरिस्थितौ अपि धर्मकामार्थपरो भवति। नायिकानां त्रयविध्यात् प्रकरणस्य 3 भेदाः भवन्ति। प्रकरणस्य 3 भेदेषु तृतीयो भेदः कुलजा वेश्या चैतन्नायिकाद्वयेन युक्तो भवति। प्रकरणमिदं कितवद्यूतकारादि विटचेटैः संयुक्तं भवति। नाटकवद् अत्रापि 5 सन्धयः न्यूनतमः 5 अंकाश्च भवन्ति। समन्वयः। मृच्छकटिकस्य कथानकं लोकाश्रितं कविकल्पितं च अस्ति। अत्र शृङ्गाररसः अंगी करुणहास्य बीभत्सादयो रसाः शृङ्गारस्य पोषकत्वेन समागताः। नायकः चारुदत्ताभिधानः कश्चन ब्राह्मणः अस्ति। अयं सत्यामपि दरिद्रतायां धर्मार्थकामसिद्धौ तत्परो विद्यते। अत्र कुलस्त्रीः धूता वेश्या वसन्तसेना चेति 2 नायिके स्तः। अतएव प्रकरणमिदं द्वितीयप्रकारकं संकीर्णं प्रकरणमस्ति। 10 रूपककारमते मृच्छकटिकं संकीर्णप्रकरणमस्ति। मृच्छकटिकम् इति नामकरणस्य अभिप्रायः। नामकार्यं नाटकस्य गर्भितार्थप्रकाशकं नायिका नायकाख्यानात् संख्या प्रकरणादिषु चेति। साहित्यदर्पणस्य उक्तिद्वयस्य अनुसारेण अस्य प्रकरणस्य नाम वसन्तसेना चारुदत्तमिति करणीयमासीत्, परन्तु ग्रन्थकारेण अस्य ग्रन्थस्य नाम मृच्छकटिकस्य षष्ठाङ्कस्य एकां सामान्यघटनाम् आधारीकृत्य मृच्छकटिकमिति कृतं। घटनायाः प्रारूपं निम्नप्रकारेण अस्ति। चारुदत्तस्य सेविका रदनिका रोहसेनाय क्रीडनार्थं मृत्तिका निर्मिताम् एकां शकटिकां ददाति। रोहसेनः तां ग्रहीतुं निषेधति। सः तादृशीमेव सुवर्णशकटिकां ग्रहीतुम् अभिलषति यादृशीं साम्प्रतमेव प्रतिवेशिनः गृहे दृष्ट्वा आगतः। सुवर्णशकटिकाया अनुपलब्धौ सः रोदिति क्रन्दति च। अस्मिन्नेव समये तम् अंके आददति। रदनिका वसन्तसेनायाः समीपम् आगच्छति। रोहसेनस्य रोदनकारणे ज्ञाते सति वसन्तसेना सुवर्णशकटिका निर्माणाय स्वकीयानि सर्वाणि स्वर्णाभूषणानि अवतार्य रोहसेनाय ददाति। अस्यां घटनायाम् आगतायाः मृच्छकटिकायाः आधारे अस्य प्रकरणस्य नाम मृच्छकटिकम् इति नाम कृतम्। मृच्छकटिकम् इति शब्दस्य व्युत्पत्तिः अस्ति मृदः शकटिका मृच्छकटिका ताम् अधिकृत्य कृतं नाटकं प्रकरणं वा मृच्छकटिकम् इति। अस्य प्रकरणस्य मृच्छकटिकम् इति नाम शब्ददृष्ट्या अर्थदृष्ट्या च आकर्षकम् औत्सुक्यवर्धकं श्रोतुं रमणीयं चास्ति इति सहृदयानाम् अनुभवः। मृच्छकटिके नाट्यशास्त्रीयतत्त्वानि। आचार्यैः रूपकाणां कथावस्तु द्विधा विभक्तमस्ति, आधिकारिकं प्रासंगिकञ्च। आधिकारिककथावस्तूनि प्रधाननायकसम्बद्धम् इति वृत्तमस्ति, अतएव आधिकारिकम् इति कथ्यते। अत्र वसन्तसेनायाः चारुदत्तस्य च प्रेमकथावस्तु आधिकारिकमस्ति। राज्ञः पालकस्य आर्यकस्य च कथावस्तु प्रासंगिकमस्ति। प्रासंगिककथा द्विधा भवति, पताका प्रकरी च। व्यापकं प्रासंगिकम् इति वृत्तं पताका इति कथ्यते, लघु इति वृत्तं प्रकरी इति कथ्यते। एतद् अतिरिक्तानि 3 तत्त्वानि अन्यान्यपि सन्ति। बीजं बिन्दुः कार्यं चेति।
एतानि पञ्च नाट्ये अर्थप्रकृतयः उच्यन्ते। उक्तमपि दशरूपके बिञ्जु बिन्दु बीज बिन्दु पताकाख्य प्रकरी कार्यलक्षणाः अर्थप्रकृतयः पञ्च ता एताः परिकल्पिताः। बीजं बीजस्य स्वरूपं साहित्यदर्पणे निम्नप्रकारेण प्रतिपादितम्। अल्पमात्रं समुद्दिष्टं बहुधा यद् विसर्पति फलस्य प्रथमो हेतुर्बीजं तदभिधीयते। अर्थात् यत् पुरा स्तोकमात्रं विनिर्दिष्टं भवति पश्चात् बहुभिः प्रकारैः विस्तारं प्राप्नोति तद् बीजम् उच्यते। यथा मृच्छकटिकस्य प्रथमे अङ्के सकारस्य उक्तिः अस्ति भाव भाव एषा गर्भदासी कामदेवता यतनोद्यानात् प्रभृति तस्य दरिद्रचारुदत्तस्य अनुरक्ता इति अस्य कथानकस्य बीजं बिन्दुः। बिन्दोः स्वरूपमस्ति अवान्तरार्थविच्छेदे बिन्दुरच्छेदकारणम् इति। अर्थात् वृत्तान्तैकदेशस्य समाप्तिप्रसङ्गे प्राप्ते सति असमाप्ति हेतु बिन्दु कथ्यते। यथा मृच्छकटिकस्य द्वितीय अंके द्यूतकराणां कथा प्रसंगेन मूलकथा यदा विच्छिन्ना एव भवति तदा कर्णपूरकस्य घटना प्रस्तुता भवति। कर्णपूरकः चारुदत्तात् प्राप्तं सुगन्धितम् उत्तरीयं वसन्तसेनायै ददाति। तत् प्राप्य सा अतीव प्रसन्ना भवति। पुनः सा तदुत्तरीयं धारयति। अनेन कर्णपूरकस्य कथा प्रसंगेन विच्छिन्ना कथा पुनः प्रारभते। अतः कर्णपूरस्य कथा प्रसंगः अत्र बिन्दुः अस्ति। पताका पताकायाः स्वरूपम् अस्ति व्यापि प्रासंगिकं वृत्तं पताकेत्यभिधीयते। अर्थात् व्यापकः उपसंहारं यावत् स्थायी प्रसंगवशात् उपस्थितः वृत्तान्तः पताकेति कथ्यते। यथा मृच्छकटिके शर्विलकस्य चरित्रं प्रकरी प्रकर्याः स्वरूपम् अस्ति प्रासंगिकं प्रदेशस्थं चरितं प्रकरीमता इति। अर्थात् प्रसंगात् उपस्थितम् एकदेशमात्रस्थितं चरितं प्रकरीति शब्देन कथ्यते। मृच्छकटिके यथा भिक्षुकस्य कार्यप्रसंगः कार्यं कार्यस्य स्वरूपम् अस्ति समापनं तु यत् सिद्धे तत्कार्यमिति सम्मतम्। अर्थात् यस्य सिद्धे सामग्री संग्रह अस्ति तत्कार्यं कथ्यते। मृच्छकटिके यथा चारुदत्तेन वसन्तसेनायाः वधूरूपेण स्वीकरणम् अस्ति। अत्र इदं ध्यातव्यं कथावस्तुनि यत् कार्यं मुख्यफलं वा भवति तदर्थं पञ्चवस्थाः मताः सन्ति। ताश्च आरम्भः यत्नः प्राप्त्याशा नियताप्तिः फलागमश्चेति एताः कार्यस्य पञ्चवस्थाः इति उच्यन्ते। नाटकीयकथावस्तुनः उपर्युक्ताः पञ्च अर्थप्रकृतयः कार्यावस्थाश्च परस्परं मिलित्वा ये भागाः भवन्ति ते पञ्चसन्धयः इति उच्यन्ते। ते च सन्ति मुखं बीजम् आरम्भः, प्रतिमुखं बिन्दु यत्नः, गर्भः पताका प्राप्त्याशा अत्र पताका अनिवार्या नास्ति, विमर्शः प्रकरी नियताप्तिः अत्र प्रकरी अनिवार्या नास्ति, निवर्हणं कार्यं फलागमश्च। अनेन प्रकारेण एतेषां नाट्यतत्त्वानां प्रयोगाः प्राचुर्येण मृच्छकटिके द्रष्टुं शक्यन्ते। मृच्छकटिके रस अलङ्कारादयः मृच्छकटिके अङ्गीरसः शृङ्गारः अस्ति। शृङ्गारस्य द्वौ भेदौ भवतः संभोगः विप्रलम्बस्य। अत्र प्रकरणे संभोगशृङ्गारः अङ्गीरसः अस्ति। एतदतिरिक्ताः विप्रलम्बशृङ्गारहास्य करुणबीभत्सवीरादयो रसाः अङ्गत्वेन समाविष्टाः सन्ति। मृच्छकटिके चारुदत्तस्य वसन्तसेनायाश्च प्रगाढं प्रेम सुन्दरतया वर्णितमस्ति। वसन्तसेना गणिका सती अपि अत्र कुलाङ्गनारूपेण वर्णिता अस्ति। वसन्तसेना गणिका सत्यपि अत्र कुलाङ्गनारूपेण वर्णिता अस्ति। येन कारणेन अत्र शृङ्गाररसः एव अङ्गी न तु शृङ्गाररसाभासः। संभोगशृङ्गारस्य परिपाकाय मृच्छकटिके विप्रलम्भस्य स्थलान्यपि रम्याणि सन्ति। हास्यरसदृष्ट्या तु मृच्छकटिकम् अद्भुतमेव प्रतिभाति। उदाहरणरूपेण प्रथमाङ्के सकारोक्ताः नैके श्लोकाः ग्रहीतुं शक्यन्ते। यथा मम मदनमनङ्गं मनमथं वर्धयन्ति निशिचशयनके मे निद्रामाक्षिपन्ति प्रसरसि भयभीता प्रस्खलन्ति स्खलन्ति मम वशमनुयाता रावणस्येव कुन्ती। एवं प्रकारेण अन्येपि श्लोकाः सन्ति येषां संख्या क्रमः 18, 19, 21, 22, 25, 28 एवं प्रकारेण बहवः श्लोकाः सन्ति। अलङ्कारयोजना मृच्छकटिके सहजतया प्रयुक्ताः उपमा रूपक उत्प्रेक्षा अप्रस्तुत प्रशंसा काव्यलिंग विशेषोक्ति समासोक्ति अर्थान्तरन्यासादयः अलङ्काराः कामपि कमनीयतामावहन्ति। एकोऽपि एतादृश अलङ्कारः कविना अत्र न प्रयुक्तः यः अनावश्यकः पृथग् यत्न निर्वर्त्यो वा भवेत्। सर्वेऽप्यलङ्काराः मृच्छकटिकस्य पद्येषु अहमहमिकया समापतन्ति। छन्दो योजना
मृच्छकटिके प्रसंगानुसारं नैकेषां छन्दसां प्रयोगः समये समये प्राकृतस्यापि विविधानि छन्दांसि प्रयुक्तानि सन्ति। भाषाशैली मृच्छकटिके संस्कृतभाषायाः प्राकृतभाषाणां विभाषाणां सरलरूपे प्रयोगः अस्ति। अल्पः समासः, लघूनि च वाक्यानि, नैके सूक्तयः अत्र भाषाशैल्याः आकर्षणकेन्द्राणि सन्ति। मृच्छकटिके सौरसेनी, अवन्तिजा, प्राच्या, मागधी, शकारी, चाण्डाली, ढक्की प्रभृतीनां प्राकृतभाषाणां प्राचुर्येण प्रयोगः कृतः अस्ति। मृच्छकटिकस्य कर्ता कः इति प्रश्ने जाते विदुषां नैकानि उत्तराणि प्राप्यन्ते। कविपरिचयः मृच्छकटिकस्य कर्ता कः इति प्रश्ने जाते विदुषां नैकानि उत्तराणि प्राप्यन्ते, यानि निम्नप्रकारेण सन्ति। मृच्छकटिकं दण्डेन रचना अस्ति इति पिशेलमहोदयः, मृच्छकटिकं भाष्यस्य रचना अस्ति इति केचन, मृच्छकटिकं कस्यचित् अज्ञातस्य कवेः रचना अस्ति इति डॉक्टर शिल्वादेवी, मृच्छकटिकस्य कर्ता शूद्रकः नास्ति इति पंडितकान्तानाथ शास्त्री, मृच्छकटिकं शूद्रकस्य रचना इति परंपरा, शूद्रकनृपस्य पुत्रस्य अधीनस्य कस्यचित् कवेः रचना अस्ति मृच्छकटिकम् इति जयशंकरलाल त्रिपाठी। उपर्युक्त प्रकारेण मृच्छकटिकस्य कर्ता कः इति प्रश्नः अनुसन्धानस्य विषयः जातः। विशेषेण इदम् इत्थम् इति कथनं प्रायः समेषां विदुषां कृते दुःसाहसमात्रमेव। तथापि यावत् किमपि प्रबलप्रमाणं नोपलभ्यते तावत् शूद्रकः एव मृच्छकटिकस्य कर्ता इति स्वीकरणं वरम्। अत्र प्रमाणमस्ति मृच्छकटिकस्य प्रस्तावना। प्रस्तावनायां मृच्छकटिकं प्रकरणत्वेन स्वीकृतमस्ति। तद्रचयितुश्च नाम शूद्रक इति उक्तमस्ति। तत्र शूद्रकस्य सामान्यपरिचयः अपि प्रदत्तोऽस्ति। य इत्थं द्विरदेन्द्रगतिश्चकोरनेत्रः परिपूर्णेन्दुमुखः सुविग्रहश्च द्विजमुख्यतमः कविर्बभूव प्रथितः शूद्रक इत्यगाधसत्वः। ऋग्वेदं सामवेदं गणितमथ कलां वैशिकीं शस्त्रशिक्षां ज्ञात्वा सर्वप्रसादाद् व्यपगततिमिरे चक्षुषी चोपलभ्य राजा नमवीक्ष्य पुत्रं परमसमुदयेनाश्वमेधेन चेष्ट्वा लब्ध्वा चायुशताब्दं 10 दिनसहितं शूद्रकोऽग्निं प्रविष्टः। शूद्रक व्यक्ति निर्धारणं। मृच्छकटिकस्य प्रस्तावनायाः श्लोकत्रयस्य अध्ययनेन जिज्ञासा जायते यत् प्रस्तावनायां यस्य शूद्रस्य उल्लेखः जातः सः ऐतिहासिकः पुरुषः कश्चन काल्पनिको वा पुरुषः। विशेषेण मतद्वयमेव समुपलभ्यते। डॉक्टर कीथ तेलंगादयो विद्वांसो शूद्रकं काल्पनिकपुरुषं स्वीकुर्वन्ति। डॉक्टर भार्गव प्रभृतयो विद्वांसो तम् ऐतिहासिकं पुरुषं स्वीकुर्वन्ति। यद् विषये मृच्छकटिकस्य विभिन्न पुस्तकानां भूमिकासु विचारः समुपलभ्यते यस्य अध्ययनेन शूद्रकः ऐतिहासिकपुरुषः आसीत् इति सिद्धं भवति। अयमेव शूद्रकः राजा कविश्च आसीत् इत्यपि सिद्धं भवति। शूद्रकस्य स्थितिकालादयः मृच्छकटिकस्य प्रणेतुः शूद्रकस्य स्थितिकालादीनां निर्धारणम् अपि विदुषां कृते सरलं नासीत्। तथापि आभ्यन्तरप्रमाणानां बाह्यप्रमाणानां च आधारेण विद्वद्भिः शूद्रकस्य स्थितिकालस्य विषये यः निष्कर्षः प्राप्तः तदनुसारेण अस्य स्थितिकालः 3य शताब्दीतः 8म शताब्दीं यावत् दोलायमानः अस्ति। विद्वद्भिः एतदवधौ विभिन्नतिथिसम्बन्धीनि नैकानि मतानि भिन्नभिन्नग्रन्थेषु स्थापितानि सन्ति, यानि सप्रमाणानि सन्त्यपि पूर्णरूपेण अकाट्यानि नैव वक्तुं शक्यन्ते। अत्र खेदस्य विषयः अस्ति यत् अद्यावधि शूद्रकस्य सर्वसम्मतः स्थितिकालः निर्णीतः नैव भवितुम् अशक्नोत्। अङ्कानुसारेण मृच्छकटिकस्य कथा वस्तु तत्समीक्षणञ्च। मृच्छकटिकं 10 अङ्कैः परिपूर्णम् एकं प्रकरणं विद्यते यस्य उपजीव्यं महाकविभासकृतं दरिद्रचारुदत्त नामकं नाटकं विद्यते। प्रस्तुतप्रकरणस्य कथावस्तु जनश्रुतौ लोककथायां वा आधारितं विद्यते। अत्र दरिद्रब्राह्मणस्य चारुदत्तस्य वेश्यायाः वसन्तसेनायाश्च प्रणयकथा विभिन्नसामाजिकप्रपञ्चैः सह वर्णिता अस्ति। भारतीय नाट्यपरम्परायानुसारेण प्रस्तुतप्रकरणस्य प्रारम्भः नान्दीपाठेन भवति, यत्र श्रद्धरा अष्टुप्छन्दोभ्यां रचितौ 2 श्लोकौ स्तः। प्रथमश्लोके भगवतः शिवस्य प्रलयोन्मुखः परमात्मनि लीनः निर्विकल्पकः समाधिः वर्णितः। अपरत्र च पार्वत्याः भुजलताभ्यां सुशोभितः भगवतः शिवस्य नीलकण्ठः। नान्दीपाठानन्तरं प्रस्तावनायाः प्रारम्भो भवति। प्रारम्भे
केषुचित् पद्येषु तद् रचयितुः तद्रचनायाश्च विषये परिचयः दत्तोऽस्ति। कविवरेण स्वप्रतिभायाः प्रमुखप्रकरणस्य कथावस्तुनः संक्षिप्तः परिचयः प्रस्तावनायामेव सूत्रधारस्य माध्यमेन प्रस्तुतः। तदनुसारेण उज्जयिन्यां द्विजसार्थवाहः युवा दरिद्रः चारुदत्तः निवसति स्म। वसन्तशोभायु वसन्तसेनागणिका यस्य गुणानुरक्ता आसीत्। अस्मिन् प्रकरणे तयोः आनन्दोत्सवाश्रिताः नीति आचरण विवाद व्यवहार खलस्वभावादयः विषयाः कविना गृहीताः सन्ति। अङ्कानुसारेण कथावस्तु निम्नप्रकारेणास्ति। प्रथमोऽङ्कः मृच्छकटिकस्य 10 अङ्काः सन्ति। कथावस्तुनो अनुसारेण समेषाम् अङ्कानां नामकरणं कृतमस्ति। प्रथमाङ्कस्य नाम अलङ्कारन्यासः अस्ति। अस्य अङ्कस्य कथावस्तु संक्षेपतया इत्थमस्ति। रचयितुः रचनायाश्च विषये परिचय निरूपणानन्तरं सूत्रधारः स्वगृहे नवमिव संविधानमवलोक्य आश्चर्यचकितः भवति। कारणे पृष्ठे सति नटीमाध्यमेन तस्य ज्ञातं भवति यत् संविधानकमिदम् अभिरूपपतिनामकव्रतस्य हेतोः कृतमस्ति। एवं श्रुत्वा सूत्रधारः पूर्वं तु क्रुद्धः भवति, पश्चात् नट्या बोधितः सन् शान्तो भवति। नटी कमपि ब्राह्मणम् उपनिमन्त्रितुं सूत्रधाराय आदिशति। सः ब्राह्मणस्य अन्वेषणाय गृहान् निर्गच्छति। मार्गे सः चारुदत्तस्य मित्रं मैत्रेयं पश्यति। सूत्रधारः तं भोजनार्थं निमन्त्रयति, परं मैत्रेयः तस्य निमन्त्रणं न स्वीकरोति। तदा सूत्रधारः प्रत्यादिष्टोऽस्मि, एतेन भवतु अन्यं ब्राह्मणम् उपनिमन्त्रयामि इत्युक्त्वा निष्कान्तः भवति। अत्रै प्रस्तावना समाप्तिमेति। प्रस्तावनानन्तरं प्रथमदृश्ये वयं मञ्चोपरि मैत्रेयं पश्यामि। मैत्रेयस्य कथनेन ज्ञायते यत् आर्यचारुदत्तस्य प्रियमित्रेण चूर्णवृद्धेन जातिकुसुमवासितः प्रवारक अनुप्रेषितः सिद्धीकृतदेवकार्यस्य आर्यचारुदत्तस्य उपनेतव्य इति। तस्मिन्नेव समये चारुदत्तः रतनिका च मञ्चे प्रविशतः। चारुदत्तस्य प्रथमपरिचये वयं तस्य निर्धनतायाः विषये जानीमः। सः कथयति, दारिद्र्याद् मरणाद् वा मरणं मम रोचते न दारिद्र्यम् इति। विदूषकः मित्रत्वात् तं बोधयति, सान्त्वयति च। अतः परं चारुदत्तः मैत्रेयं मातृभ्यो बलिं दातुम् आदिशति। मैत्रेयः राजपथे गन्तुं भयं प्रकटयति। चारुदत्तः तं तत्रैव स्थातुं कथयति, स्वयं च समाधिं निवर्तयति। प्रथमाङ्कस्य द्वितीयदृश्ये बिट्सकारचेतैः अनुगम्यमाना वसन्तसेना आत्मरक्षणाय येन केन प्रकारेण चारुदत्तस्य गृहे प्रविशति। अत्र सकार अन्धकारे उपस्थितां रदनिकां वसन्तसेना बुद्ध्या गृह्णाति। सा प्रतिवादं करोति। तस्मिन्नेव समये विदूषकः गृहात् बहिः आगच्छति। रदनिकां प्रति अन्यायपूर्णम् अवदनमाचरणं दृष्ट्वा सकारं बलात् बहिर्गन्तुं कथयति। बिटः विदूषकं परिचिनोति, क्षमां च याचते। अत्र चारुदत्तः वसन्तसेनां रदनिका बुद्ध्या बालकं रोषिणम् अन्तः नेतुं कथयति। स तं शिशुम् आच्छादयितुम् उत्तरीयम् अपि प्रक्षिपति। तदुत्तरीयस्य सुगन्धेन प्रसन्ना वसन्तसेना अनुमिनोति यत् सत्यामपि निर्धनतायां चारुदत्तस्य यौवनम् उदासीनं न भवितुम् अशक्नोत् इति। वसन्तसेना तूष्णीं स्थिता भवति। अस्मिन्नेव अन्तराले विदूषकः रदनिकायाः अपमानस्य घटनां विहाय सर्वं वृत्तान्तं चारुदत्तं कथयति। अतः परं वसन्तसेना स्वाभूषणानि न्यासरूपेण चारुदत्तस्य पार्श्वे स्थापयितुम् इच्छति। चारुदत्तः अपि प्रस्तावमिमं स्वीकरोति। चारुदत्तः विदूषकश्च वसन्तसेनां तद्गृहं गमयतः चारुदत्तः आभूषणानां रक्षणस्य दायित्वं दिने तु वर्धमानकाय रात्रौ च विदूषकाय निर्धारयति। अत्रैव प्रथमाङ्कः समाप्तिमेति। द्वितीयाङ्कस्य नाम द्यूतकरसंवाहकः अस्ति। अस्मिन् अंके 4 दृश्यानि सन्ति। तत्र प्रथमदृश्ये वसन्तसेना मदनिका च मञ्चे प्रविशतः। मदनिका वसन्तसेनायाः उदासीनतां दृष्ट्वा अस्याः कारणं पृच्छति। सा चारुदत्तं प्रति स्वप्रेम्णः रहस्यं प्रकटयति। द्वितीयदृश्ये द्यूतक्रीडायां पराजितः संवाहकः रङ्गमञ्चे आगच्छति। सः द्यूतं भृशं निन्दति। आत्मरक्षणार्थं मूर्तिरहितमन्दिरे गत्वा देववत् निश्चलः भूत्वा तिष्ठति। तस्मिन्नेव समये तम् अन्विष्यन्तौ माथुरद्यूताध्यक्षौ तत्रैव आगच्छतः। तत्रैव मन्दिरे संवाहकं तौ गृह्णीतः ताडयतश्च। तृतीयदृश्ये भयात् पलायितः संवाहकः वसन्तसेनायाः गृहे प्रविशति। तम् अनुधावन्तौ संवाहकदुर्धरकौ तत्रैव गच्छतः। संवाहकः वसन्तसेनायाः समक्षं स्वपरिचयं दत्त्वा आत्मानं चारुदत्तस्य सेवकचरं कथयति। वसन्तसेना आभूषणप्रदानेन तं ऋणमुक्तं करोति। द्यूतपराजयेन खिन्नः संवाहकः बौद्धभिक्षुः भवितुं गच्छति। तृतीयोऽङ्कः
सन्धिच्छेदनाख्यस्य तृतीयाङ्कस्य प्रथमे दृश्ये चारुदत्तस्य चेतः मञ्चे प्रविशति कथयति च कापि बेलारि चारुदत्तस्य गान्धर्वं श्रोतुं गतस्य अतिक्रामति अर्धरजनी अद्यापि नागच्छति इति। अतः परं चेटः शयितुं गच्छति। द्वितीये दृश्ये चारुदत्तः विदूषकस्य रङ्गमञ्चोपरि आगच्छतः तौरेभिलस्य गीतं श्रुत्वा स्वगृहे प्रविशतः वर्धमानकः द्वारमुद्घाटयति। चेटः कथयति रात्रौ स्वर्णभाण्डस्य रक्षणं विदूषकस्य कर्तव्यमस्ति इति श्रुत्वा स्वर्णभाण्डं गृहीत्वा मैत्रेयः चारुदत्तेन सह शयितुं गच्छति। तृतीयाङ्कस्य तृतीये दृश्ये शर्विलकः प्रविशति। सः चौर्यकलायाः स्वकीयं नैपुण्यं प्रशंसति। स सन्धिच्छेदनं कृत्वा चारुदत्तस्य गृहे प्रविष्टो भवति। विदूषकः सुवर्णभाण्डरक्षणस्य दुश्चिन्तायां निमग्नः अस्ति। सः स्वप्ने शब्दायते चौर्यभयात् सुवर्णभाण्डं चारुदत्तस्य दातुमिच्छति, परन्तु दौर्भाग्यात् चौरः शर्विलकः तत्सुवर्णभाण्डं गृह्णाति। चारुदत्तः सन्धिच्छेदनं विलोक्य चौरं प्रशंसति। चौरः रिक्तहस्तः न गतः इति कृत्वा पूर्वं सन्तोषं प्रकटयति। यदा स स्मरति यत् सुवर्णभाण्डं वसन्तसेनायाः न्यासः अस्ति तर्हि स मूर्छितो भवति। इमां घटनां श्रुत्वा चारुदत्तस्य धर्मपत्नी धूता स्वपतेः लोकापवादात् रक्षणाय स्वमातृगृहात् प्राप्तां रत्नमालां विदूषकस्य ददाति। चारुदत्तः स्वप्रतिष्ठां रक्षितुं तां रत्नमालां वसन्तसेनायाः पार्श्वे प्रेषयति। सः चौर्यघटनायाः निन्दा लोके मा प्रसरेत् इति विचार्य वर्धमानकम् आदिशति यत् एताभिः इष्टकाभिः सन्धिः शीघ्रं सुसङ्गतः क्रियतामिति। अतः परं चारुदत्तः सन्ध्याम् उपासितुं गच्छति। चतुर्थो अङ्कः अस्य अङ्कस्य नाम मदनिका शर्विलकः अस्ति। अत्र एतयोः प्रणयस्य चित्रणं वर्णितमस्ति। शर्विलकः अपहृतानि आभूषणानि मदनिकायै ददाति और मदनिका तानि आभूषणानि स्वचातुर्येण वसन्तसेनायै शर्विलकमाध्यमेन दापयति। वसन्तसेना सम्पूर्णं रहस्यं ज्ञातुं समर्था भवति। सा अति उदारतया शर्विलकम् अनुरुन्धते यत् सः मदनिकां पत्नीभावेन गृह्णाति इति। यतोहि चारुदत्तस्य निर्देशः यत् यः कश्चनपि आभूषणानि आनीय दास्यति तस्मै मदनिका समर्पयिष्यते। अन्ततः वसन्तसेना तौ स्वशकटिकायां स्थापयित्वा प्रेषयति। अन्तिमे दृश्ये मैत्रेयः वसन्तसेनायाः गृहं गच्छति। तस्याः भव्यप्रासादं च दृष्ट्वा आश्चर्यान्वितः भवति। तदनु वसन्तसेना विदूषकस्य स्वागतं करोति। पञ्चमोऽङ्कः अस्य अङ्कस्य शीर्षकः अस्ति दुर्दिनम्। अत्र वर्षायाः स्वाभाविकं वर्णनमस्ति। घनान्धकारे वर्षामये वातावरणे वसन्तसेना चारुदत्तस्य गृहं गच्छति। चारुदत्तः वसन्तसेनायाः स्वागतं करोति। वस्त्राणाम् आर्द्रत्वात् तस्याः कृते अन्यानि वस्त्राणि ददाति। विदूषकः वसन्तसेनाम् आगमनस्य कारणं पृच्छति। वसन्तसेनायाः चेटी कथयति यत् अस्माकं स्वामिनी इदं प्रष्टुम् आगता अस्ति यत् भवदीयायाः रत्नमालायाः मूल्यं कियत् अस्ति इति। सा तां स्वकीयां मत्वा द्यूते पराजितवती अस्ति इत्युक्त्वा सा सुवर्णभाण्डं प्रददाति। चारुदत्तः विदूषकस्य सुवर्णभाण्डं दृष्ट्वा आश्चर्यचकितो भवतः। तदनु चेटी सुवर्णभाण्डस्य प्राप्ते सम्पूर्णं वृत्तान्तं विदूषकस्य कर्णे कथयति। विदूषकः चारुदत्तमपि सर्वम् आवेदयति। सर्वं वातावरणम् आनन्दमयं भवति। विदूषकः प्रिययुगलेन सह किञ्चित् विनोदं करोति। वर्षां दृष्ट्वा तौ गृहाभ्यन्तरे गन्तुं निर्दिशति। अङ्केऽस्मिन् वसन्तसेनया अप्रतिकूलभौतिकपरिस्थितिषु चारुदत्तस्य गृहे अभिसारः कृतः। अतः एव अस्य अङ्कस्य नाम दुर्दिनमस्ति। षष्ठोऽङ्कः अस्य अङ्कस्य नाम प्रवहण विपर्ययः अस्ति। अस्मिन् अङ्के वसन्तसेना भ्रमवशात् चारुदत्तस्य शकटिकायाम् अस्थित्वा सकारस्य शकटिकायां तिष्ठति। तत्र कारागारतः पलायितः आर्यकः भ्रमन् तत्र आगच्छति। सः वसन्तसेनायाः द्वारस्थितायां चारुदत्तस्य शकटिकायां तिष्ठति। वर्धमानकः बन्धनझङ्कारे जानाति यत् वसन्तसेना प्रवहणे अतिष्ठदिति। ततः प्रवहणं प्रेरयति। अस्मिन्नेव प्रकरणे प्रवहणविपर्ययस्य रहस्यमपि सन्निहितमस्ति। सप्तमोऽङ्कः अस्य अङ्कस्य प्रारम्भे चारुदत्तविदूषको जीर्णोद्यानस्य शोभाम् अवलोकयन्तौ दृश्यते। चारुदत्तः वसन्तसेनायाः आगमने विलम्बं दृष्ट्वा चिन्तः इव दृश्यते। तस्मिन्नेव समये वर्धमानकः प्रवहणमादाय आगच्छति। प्रवहणम् अवलोक्य उभौ प्रसन्नौ भवतः। चारुदत्तस्य अनुरोधेन वसन्तसेनाम् अवतारणाय विदूषकः यवनिकाम् अपसार्य पश्यति। कथयति च अत्र तु वसन्तसेना नास्ति वसन्तसेनो अस्ति इति। चारुदत्तः कथनमिदम् उपहासमात्रं मनुते। स स्वयमेव प्रवहणे पश्यति। तदा आर्यकः करबद्ध प्रार्थनां कुर्वन् कथयति अहं
गोपालः शरणागतोऽस्मि अहं गोपालपुत्रकः आर्यकः अस्मि इति चारुदत्तः स्वप्रकृत्यनुसारेण तस्मै अभयदानं करोति। तदा देशेन वर्धमानकः आर्यकस्य चरणयोः लवशृङ्खलां कृन्तति। आर्यकः क्षमां याचते, परन्तु चारुदत्तः उपकृतमिदं स्वकीयं सौभाग्यं मनुते। तथा च सः परामृशति यत् सः प्रवरणारूढः सन् पलायनं कुर्यात्, यतोहि तस्मिन् मार्गे प्रायः राजपुरुषाः भ्रमन्ति। चारुदत्तः विदूषकश्च तं प्रेष्य राजभयात् शीघ्रमेव तस्मात् स्थानात् गच्छतः। अष्टमोऽङ्कः। अत्र षष्ठे अङ्के घटितस्य प्रवणविपर्ययस्य परिणामयोः एकः परिणामः सप्तमे अङ्के घटितः, अपरश्च अष्टमे अङ्के। अस्य अङ्कस्य नाम अस्ति वसन्तसेनामोटनमिति। वसन्तसेना भ्रमात् सकारस्य प्रवणे अतिष्ठत्, अतः सा चारुदत्तस्य स्थानम् अगत्वा सकारस्य सामीप्यं प्राप्नोति। तत्र सकारः तत्समक्षं प्रणयप्रस्तावं स्थापयति। वसन्तसेना तं प्रणयप्रस्तावं कथमपि न स्वीकरोति। तदा सः तस्याः कण्ठदेशं दृढं गृहीत्वा मृतप्रायां तां पत्रेषु निगूहति। अस्याः घटनायाः विषये यदा विटस्य ज्ञातं भवति तदा सः अतीव दुःखी भवति। सः सकारं भृशं निन्दति। सकारः सुवर्णादिना विटं वशीकृत्य वसन्तसेनायाः वधस्य आरोपम् अन्यस्मिन् जने पातयितुम् इच्छति। विटः प्रस्तावमिमं न स्वीकरोति। एवं सति सकारः आरोपमिमं विटे एव साधयति। विटः सकारस्य सङ्गं विहाय शर्विलकं प्रति गच्छति। अङ्कस्य अन्तिमे दृश्ये भिक्षोः शक्प्रवेशः भवति। सः स्वचीवरस्य प्रसारणार्थं स्थानं पश्यति। तस्मिन्नेव समये वसन्तसेना स्वहस्तं दर्शयति। पुनः भिक्षुः तां विश्रामाय अन्यत्र नयति। नवमो अङ्कः। अस्य अङ्कस्य नाम व्यवहारः इति कृतमस्ति। अत्र न्यायालयस्य दृश्यमस्ति यत्र सकारः चारुदत्ते वसन्तसेनायाः वधविषयकं कृपणचेष्टितं पातयति। सकारः अधिकरणमण्डपं प्रविश्य सूचयति यत् अहो अधिकरणभोजकाः केनापि कुपुत्रेण अर्थकल्यवर्तस्य कारणात् शून्यं पुष्पकरण्डकं जीर्णोद्यानं प्रवेश्य बाहुपाशबलात्कारेण वसन्तसेना मारिता न मया इति। एवं प्रकारेण दैव दुर्विपाकात् न्यायालये चारुदत्तः अपराधी सिद्धो भवति। दशमोऽङ्कः। अस्य अङ्कस्य नाम संहारः अस्ति। अत्र परिस्थितयः परिवर्तिताः भवन्ति। अङ्कस्य प्रारम्भे चाण्डालद्वयेन अनुगम्यमानः चारुदत्तः प्रविशति। इदानीं चारुदत्तः रक्तचन्दनलेपादिना बध्य पुरुष इव प्रतिभाति। श्मशानं प्रति नीयमानं चारुदत्तम् अवलोक्य उज्जयिन्याः जनाः दुःखं प्रकटयन्ति। विदूषकः चारुदत्तस्य पुत्रं रोहसेनमादाय तत्र उपस्थितो भवति। विदूषकः रोहसेनश्च चाण्डालं चारुदत्तस्य रक्षणाय प्रार्थयते। चाण्डालः बालकस्य पितृप्रेम प्रशंसति। किञ्चित् क्षणानन्तरं सर्वे द्वितीये घोषणास्थले गच्छन्ति। पुनः घोषणां च कुर्वन्ति। यां श्रुत्वा सकारस्य भवने बद्धः स्थावरकः उच्चैः कथयति यत् वसन्तसेना चारुदत्तेन न हता अपितु सकारेण हतास्ति। परं दौर्भाग्यात् कोऽपि जनः स्थावरकस्य शब्दं न श्रोतुम् अशक्नोत्। तृतीये घोषणास्थले सकारस्य निर्देशेन ताडनभयं प्रदर्श्य चारुदत्तस्य मुखेन बलात् घोषणां कारयन्ति यत् भूनगरवासिनः मयैव मारिता वसन्तसेना इति। अतः परं परिस्थितयः परिवर्तिताः भवन्ति। यदा चाण्डालः चारुदत्तोपरि प्रहर्तुं सज्ज एव भवति तस्मिन्नेव समये बौद्धभिक्षुः वसन्तसेनया सह तत्र उपस्थितो भवति। तां जीवितां दृष्ट्वा चारुदत्तं चाण्डालः मुक्तं करोति। तदैव राज्यसत्तायाः परिवर्तनं भवति। पालकं हत्वा आर्यकः राजा भवति। चारुदत्तस्य स्थाने सकारः मृत्युदण्डस्य भाजनं भवति। तस्मिन्नेव समये केचन सकारम् आबध्य तत्र आनयन्ति। सकारः चारुदत्तस्य चरणयोः पतित्वा प्राणरक्षणं प्रार्थयते। चारुदत्तः तस्मै अभयदानं करोति। अङ्कस्य अन्तिमे दृश्ये धूतायाः चितारोहणं वसन्तसेनया सह तस्याः मेलनं वर्णितमस्ति। अस्मिन् आनन्दमयी वातावरणे भरतवाक्येन सह प्रकरणं सम्पन्नं भवति। समीक्षणं शूद्रक विरचितं वृक्षकटिकं सम्पूर्णनाट्यसाहित्ये एकम् अद्वितीयं प्रकरणमस्ति। इदं प्रकरणं न केवलं कथानकदृष्ट्या अपितु चरित्रचित्रणदृष्ट्या भाषाशैली रसयोजनादिदृष्ट्या संस्कृतनाट्यपरम्परायां स्वकीयं विशिष्टं स्थानं बिभर्ति। सर्वैः भारतीयैः पाश्चात्यैः च मनीषिभिः एकेन स्वरेण अस्य प्रकरणस्य श्रेष्ठत्वं स्वीकृतं वर्तते। तेषां मतानुसारेण इदं प्रकरणम् अखिलसंस्कृतनाट्यसाहित्ये स्वसादृशे एकाकी एव संस्कृतनाट्यसाहित्ये
प्रायः नाटकानां प्रकरणानां वा कथावस्तु राज्यपरिवारेण उच्चस्तरीयपरिवारेण वा सम्बद्धं भवति, परम् अस्य प्रकरणस्य कथावस्तु मध्यमवर्गस्य निम्नवर्गस्य च जनैः सम्बद्धमस्ति। इदं प्रकरणं यथार्थवादी प्रकरणमस्ति। दरिद्रतायाः यादृशं सामाजिकं चित्रम् अस्मिन् प्रकरणे कृतमस्ति, तादृशम् अन्यत्र दुष्प्राप्यमस्ति। दरिद्रतायाः सन्दर्भे चारुदत्तस्य इदं कथनं मर्मस्पर्शि विद्यते। दारिद्र्याद् मरणाद् वा मरणं मम रोचते न दारिद्र्यम् अल्पक्लेशं मरणं दारिद्र्यम् अनन्तकं दुःखम्। उपसंहाररूपेण भवद्भिः मृच्छकटिकस्य सामान्यपरिचयः इति पाठस्य अध्ययनं कृतं। तत्र भवद्भिः दृष्टं मृच्छकटिकम् इति नाम कथं जातं। यथा मालतीमाधवं तथैव वसन्तसेनाचारुदत्तम् इति नाम भवेत्, परन्तु षष्ठाङ्कस्य घटितां घटनां ध्यानं निधाय कविवरेण अस्य प्रकरणस्य नाम किमपि विलक्षणं मृच्छकटिकम् इति कृतम्। एतद् नाम कियत् सौन्दर्यतापादकं कियत् आकर्षकमस्ति इति सहृदयानाम् अनुभवः। भवद्भिः रूपकस्य विषयेपि अत्र पठितं। रूपकस्य किं स्वरूपं भवति, कति विधानि च रूपकाणि भवन्ति। तदनन्तरं मृच्छकटिकस्य यः कविः वर्तते, ग्रन्थकारः वर्तते, मृच्छकटिकस्य लेखकः वर्तते शूद्रकः, तस्य विषयेपि भवद्भिः समयादिकं ज्ञातम्। अतः परं मृच्छकटिकस्य कथावस्तु यद् विद्यते, अङ्कानुसारेण या कथावस्तु विद्यते, तस्मिन् विषये भवद्भिः अधीतं। धन्यवादः। नमस्कारः।